upon him. Madine mochanam pumsam jalasnanam dine dine sakratvidambasi snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavyam Kimmanye Shastra Vistare Ya Swayam Padmanabhasya Mukha Padma Vinisruta. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all the Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnorvakrad vinisritam Gita gangodakam pitva punarjanmana vidyate. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of Mahabharata, and it is spoken by the Lord Krishna himself. Sarvopanishadodgavo Dogda Gopalanandana Pato Vatsa Sudhir Bhokta Dugdham Gitamritam Mahat. This Gitopanishad, Bhagavad Gita, is the essence of all Upanishad. Is just like a cow, and Lord Krishna, who is famous as a cowherd boy, is milking this cow. Arjuna is like a calf, and the learned scholars and pure devotees are to drink this nectarian milk of Bhagavad Gita. Ekam Shastram Devaki Putra Gitam Eko Devo Devaki Putra Eva Eko Mantrasya Tasya Namani Yani Karmapi Ekam Tasya Devasya Seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, and one prayer. The chanting of his name, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of Supreme Personality of Godhead. Hare Krishna. Hare Krishna, Mataji. You can start sharing from chapter 1. Sure. Yes, Shweta. Requesting all the reciters, please raise your hand or add chapter number to your name so that it will be easy for me to locate you. Yes, Shweta KV, please unmute. Hare Krishna, Mataji. Om Shri Paramatmane Namaha. Ath Prathamodhyayah Arjuna Vishada Yogaha. Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samaveta Yuyutsavaha Mamakav Pandavaschaiva Kimakurvata Sanjaya. Sanjaya Uvacha Drishtva tu Pandavanīkam Vyudham Duryodhanastada Acharyamupasangamya Raja Vachanamabravīt
पश्यैतां पाण्डुपुत्राणाम् आचार्या महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तम नायका मम सैन्यस्य सम्नार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशास्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं द्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकेश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे
योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रा पश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुराः पौत्राः श्याला सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्ह वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येत्येन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च
पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण हरे राम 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 हरे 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 कृष्ण। भानुमति, प्लीज अनम्यूट। हरे कृष्णा भानुमति। अथ द्वितीयोऽध्यायः सांख्ययोगः। तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कृतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्याजुष्टम अस्वर्गम् अकीर्तिकरमर्जुन क्लैम्बं मास्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्सामि पूजार्हा वरिसूदन। गुरो न हत्वा हि महानुभावं श्रेयो भोक्तं वेक्षमपीह लोके हत्वार्थकामंस्तु गुरोनिहैव भुञ्जीय भोगं रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नु जयेयुः योनेव हत्वा निजजीवशामः तेव स्थिताः प्रमुखे धार्तराष्ट्रः कार्पण्यदोषोपहत स्वभाव पृच्छ्वामि तं धर्मसम्मूढचेताः यच्छ्रेयसा निश्चितं ब्रूहि तन्मे शिष्यैस्तेहां शाधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोष्पणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नवृद्धं राजं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त ऋषिकेशं गुडाकेशः परन्तप नायोत्सयति गोविन्दम् उक्त्वा तोष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोचनन्याशोचत्वं प्रज्ञावान्दश्च भाषसे गतासु न गतासुं च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं
न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तस्त्रममुह्यते मार्तस्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्यः तां स्थितिक्षस्व भारत यं हि न व्यतयन्त्येते पुरुषं पुरुषशब समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टवन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशितो तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्यः न कश्चित् कर्तुमर्हसि अन्तवन्त इमे देहा नित्यस्योक्तः शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत ये येनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते व कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिं नित्यं यायेनामजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृहाणि नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापोर्न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोषयेव च नित्यः सर्वगतः स्थाणु अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्यैनं नानुशोचितुमर्हसि अतः चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाभावो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्योर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनं मनः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवोऽध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्षः न विकम्पितुमर्हसि धर्मादि युद्धश्रेयो न क्षत्रियस्य न विद्यते यदृच्छय चोपपन्नं स्वर्गद्वारमपामृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अवचेत्वमिमं धर्मं संग्राम न करिष्यति ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां संभवितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादु परतं मस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यस्यासि लाघवम् अवाच्यवान्दश्च बहून् वदिष्यन्ति तवाहिताः निधं तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृष्णु लाभलाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते विहिता सांख्ये बुद्धिर्योगत्वमां शृणु बुद्ध्वा युक्तो यया पार्थ
कर्म बंधं प्रहास्यसि नेह विक्रमं नाशोस्ते प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मका बुद्धिर् एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिना यामिमां पुष्टितां वाचां प्रबद्धन्त्य विपश्चितः वेदवादारतः पार्थ नान्यादस्तीति वादिनः कामात्मनः स्वर्गपरः जन्म कर्म फलप्रदा क्रिया विशेष बहुला भोगैश्वर्य गतिं प्रति भोगैश्वर प्रसक्तानां तयापहृत चेतसा व्यवसायात्मका बुद्धिः समादौ न विधीयते त्रैगुण्य विषया वेदः निस्त्रैगुण्यो भवार्जना निर्द्वन्द्वो नित्य सत्वस्थः निर्योगक्षेम आत्मवान् योवानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भुर् मा ते संगोस्त्व कर्मणि योगस्थ कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो नमो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोग धनञ्जय बुद्धौ शरणमन्विच्छ कृपाणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यस्तितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यदा स्थास्यसि निश्चला समाधानचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाध्यस्तस्य केशव स्थितिः किं प्रभाषेत किमासीत् व्रजेति किं श्रीभगवानुवाच प्रजहाति यदा काम सर्वान् पार्थमनोगतान् आत्मन्येवात्मनां तुष्टः स्थितः प्रज्ञस्तजोच्यते दुःखेषु दिग्धमनाः सुखेषु विगतस्पृहा वीतरागभयक्रोधः स्थितिर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तः प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा सम्मरते चायं कूर्मोहाङ्गेन सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषयो विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोपस्य परं दृष्ट्वा निवर्तते यततो हि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषोपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रंशः बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषु वियुक्तेस्तु विषयानिन्द्रियैश्चरम् आत्मवैशैर्विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यशुः बुद्धिर्पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य नाचायुक्तस्य भावना नाचाभावयुतः शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनो न विधीयते तदस्य हरति प्रज्ञं वायुर्नाममिवाञ्छसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति साम्यमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः
अपूर्यमाणामचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे न शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृशः निर्ममो निरहङ्कारः न शान्तिमधिगच्छति एषा भ्रामि स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा सामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 कृष्ण राम कृष्ण हरे हरे राम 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 हरे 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 కప్పు వచ్చేసేదండి తప్పే Hare Krishna. That would be nice if the reciters on their video. Unless and until if you have connection problem, that's okay. Otherwise, reciters are requested to on their video. Hare Krishna. Yes, Kamala Bhatt. Hare Krishna, Kamala Bhatt. Please unmute. Please start. ಹರೇ ಕೃಷ್ಣ ಪ್ಲೀಸ್ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ ಸ್ಟಾರ್ಟ್ ಮಾಡಿ. ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿಲ್ಲ. ಈಗ ಅನ್ಮ್ಯೂಟ್ ಅಲ್ಲಿ ಇದ್ದೀರಿ, ಮತ್ತೆ ಮ್ಯೂಟ್ ಮಾಡ್ತಾ ಇದೀರಿ. ಮ್ಯೂಟ್ ಮಾಡ್ಕೋಬೇಡಿ, ಅನ್ಮ್ಯೂಟ್ ಅಲ್ಲೇ ಇರಿ. ಈಗ ಸ್ಟಾರ್ಟ್ ಮಾಡಿ. ನೀವು ಮತ್ತೆ ಮ್ಯೂಟ್ ಮಾಡ್ಕೊಳ್ತಾ ಇದ್ದೀರಿ. ಮ್ಯೂಟ್ ಮಾಡ್ಕೋಬೇಡಿ, ಹಾಗೆ ಇರ್ಲಿ. ಹರೇ ಕೃಷ್ಣ. ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ ಕಮಲ ಭಟ್ ಅವರೇ, ಕೇಳ್ತಾ ಇಲ್ಲ ನೀವೇನ್ ಹೇಳೋದು. ಅನ್ಮ್ಯೂಟ್ ಅಂತೇಳಿ ಮತ್ತೆ ಮ್ಯೂಟ್ ಮಾಡ್ತಾ ಇದ್ದೀರಲ್ಲ ನೀವು. ಹರೇ ಕೃಷ್ಣ. ಅನ್ಮ್ಯೂಟ್, ನೀವು ಮ್ಯೂಟ್ ಅಲ್ಲಿ ಇದ್ದೀರಿ, ದಯವಿಟ್ಟು ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಸ್ಟಾರ್ಟ್ ಮಾಡಿ ಈಗ. ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ಶ್ರೀಮದ್ಭಗವದ್ಗೀತಾ ಅಥ ತೃತೀಯೋऽಧ್ಯಾಯಃ ಕರ್ಮಯೋಗಃ. ಅರ್ಜುನ ಉವಾಚ ಜ್ಯಾಯಸಿ ಚೇತ್ ಕರ್ಮಣಸ್ತೆ ಮತಾ ಬುದ್ಧಿರ್ಜನಾರ್ದನ ತತ್ಕಿಂ ಕರ್ಮಣಿ ಘೋರೆ ಮಾಂ ನಿಯೋಜಯಸಿ ಕೇಶವ. ವ್ಯಾಮಿಶ್ರೇಣೇವ ವಾಕ್ಯೇನ ಬುದ್ಧಿಂ ಮೋಹಯಸೀವ ಮೇ ತದೇಕಂ ವದ ನಿಶ್ಚಿತ್ಯ ಏನ ಶ್ರೇಯೋಹಮಾಪ್ನುಯಾಮ್. ಶ್ರೀ ಭಗವಾನುವಾಚ ಲೋಕೇಸ್ಮಿನ್ ದ್ವಿವಿಧಾ ನಿಷ್ಠಾ ಪುರಾ ಪ್ರೋಕ್ತಾ ಮಯಾ ನಘ ಜ್ಞಾನಯೋಗೇನ ಸಾಂಖ್ಯಾನಾಂ ಕರ್ಮಯೋಗೇನ ಯೋಗಿನಾಂ ನ ಕರ್ಮಣಾ ಮನಾರಂಭಾತ್ ನೈಷ್ಕರ್ಮ್ಯಂ ಪುರುಷೋಶ್ನುತೆ ನ ಚ ಸನ್ಯಸನಾದೇವ ಸಿದ್ಧಿಂ ಸಮಧಿಗಚ್ಚತಿ ನ ಹಿ ಕಶ್ಚಿತ್ ಕ್ಷಣಮಪಿ ಜಾತು ತಿಷ್ಠತ್ಯ ಕರ್ಮಕೃತ್ ಕಾರ್ಯತೆ ಹ್ಯವಶಃ ಕರ್ಮ ಸರ್ವ ಪ್ರಕೃತಿರ್ಜೈರ್ಗುಣೈಃ ಕರ್ಮೇಂದ್ರಿಯಾಣಿ ಸಂಯಮ್ಯ ಯಸ್ತೆ ಮನಸಾ ಸ್ಮರನ್ ಇಂದ್ರಿಯಾರ್ಥಾನ್ ವಿಮೂಢಾತ್ಮ ಮಿಥ್ಯಾಚಾರಃ ಸ ಉಚ್ಯತೆ ಯಸ್ತ್ವಿಂದ್ರಿಯಾಣಿ ಮನಸಾ ನಿಯಮ್ಯಾರಭತೆ ಅರ್ಜುನ ಕರ್ಮೇಂದ್ರಿಯೈಃ ಕರ್ಮಯೋಗಂ ಅಸಕ್ತಃ ಸ ವಿಶಿಷ್ಯತೆ ನಿಯತಂ ಕುರು ಕರ್ಮತ್ವಂ ಕರ್ಮಧ್ಯಾಯೋ ಹ್ಯಕರ್ಮಣಃ ಶರೀರಯಾತ್ರಾಪಿ ಚ ತೇ ನ ಪ್ರಸಿದ್ಧೇದ ಕರ್ಮಣಃ ಯಜ್ಞಾರ್ಥಾತ್ ಕರ್ಮಣೋನ್ಯತ್ರ ಲೋಕೋಯಂ ಕರ್ಮ ಬಂಧನಃ ತದರ್ಥಂ ಕರ್ಮ ಕೌಂತೆಯ ಮುಕ್ತಸಂಗ ಸಮಾಚರ ಸಹ ಯಜ್ಞಾಃ ಪ್ರಜಾಃ ಸೃಷ್ಟ್ವಾ ಪುರೋವಾಚ ಪ್ರಜಾಪತಿಃ ಅನೇನ ಪ್ರಸವಿಷ್ಯಧ್ಯಂ ಧ್ವಂ ಏಷವೋಸ್ತ್ವಿಷ್ಟಕಾಮಧುಕ್ ದೇವಾನ್ ಭಾವಯತಾನೇನ ತೇ ದೇವಾ ಭಾವಯಂತು ವಃ ಪರಸ್ಪರಂ ಭಾವಯಂತಃ ಶ್ರೇಯಪರಮಾಪ್ಸ್ಯಥ ಇಷ್ಟಾನ್ ಭೋಗಾನ್ ಹಿ ದೇವೋ ವಾ ದಾಸ್ಯಂತೆ ಯಜ್ಞಭಾವಿತಾಃ
तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुञ्चन्ते सर्वकिल्बिषैः भुजन्ते त्वगं पापा ये शचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तिकं चक्रं नानुवर्तय यतीहयः अघायुरिन्द्रियारामो मोघं पाठ सञ्जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मण्यैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवोत्तरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्त्रितः मम वर्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहम् शङ्करस्य च कर्तास्याम् उपहन्यामि माः प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्याध्यात्मचेतसा निर्ममो भूत्वा युध्यस्व विगतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुञ्चन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्निः एतादर्शो मलेन च एताल्भेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा
कामरूपेण कौन्तेय दुष्पूरेणानलेव च इन्द्रियाणि मनोबुद्धिः अस्साधिष्ठानमुच्यते एतैर्विमोहयत्येषा ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ आत्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः ये बुद्धे परस्तुतः स्तुसः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां श्रीयोगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna Krishna, Krishna, Krishna Hare Krishna, Hare, Hare Hare Hare, Rama, Rama Rama, Hare Hare, Hare Rama, Hare Krishna Hare Hare, Krishna, Hare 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 Krishna, Rama, Hare Rama, Rama Rama, Hare Hare. Hare Hare. Yes, Chitra Ramaswamy. Hare Krishna. हरे कृष्णा माताजी। Hare Krishna. ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहम् अव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः सकाले नेहे मनत्महता योग नष्ट परन्तप स एवायं मया तेऽद्य योग प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद्विजानीयाम् त्वामदौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवान्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्माणं सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारम् अपि मां विद्य कर्तारम् अव्ययम्
न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तकृत्स्न कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तम् आहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयाः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवम् एवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञे एवोपजुह्वति श्रोतादीनिन्द्रियाण्यन्ये संयम्यागीषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वानीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नित्याहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्यते यज्ञविदः यज्ञशपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति यज्ञास्य कुतोऽन्यकुरु सत्तम एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात्
ज्ञानयज्ञा परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि दक्ष्यास्यात्मनि अथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवैनेव वृजिनं सन्तरिष्यसि यतैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः सम्यक् येतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञाश्चाश्रद्धधानाश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबन्धन्ति धनञ्जय तस्माद् अज्ञानसम्भूतं हृत्संज्ञानाशिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्यायः। हरे कृष्णा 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 हरे कृष्णा हरे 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 राम हरे राम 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 हरे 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 कृष्णा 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 राम हरे हरे राम राम हरे हरे राम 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 हरे हरे। Yes, Parth. Please unmute. हरे कृष्ण माता जी। Hare Krishna. ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ पंचमोऽध्यायः। अर्जुन उवाच संन्यासं कर्मणा कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्री भगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तपोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ति न पंडिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत् सांख्ये प्राप्यते स्थानं तदैर्गैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः
सर्वभूतात्म भूतात्मा कुर्वन्नपि न लिप्यते नैव किंचित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन्निशन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्ता करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मोहन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषान्नाशिततात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छत्यं पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहर्षेत् प्रियं प्राप्यं नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिर्सम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेषु सक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्ततारामस्तथाञ्जत्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तत इदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यांश्चक्षुष्वैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सूरदं सर्वभूतानां ध्यात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे राम हरे राम हरे राम राम हरे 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 राम हरे हरे सीमा सोनी प्लीज अनम्यूट।
जी हरे कृष्ण माता जी। हरे कृष्ण। अध्याय 6 ध्यान योग। श्री भगवानुवाच अनाश्रितः कर्म फलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसंकल्पो योगी भवति कश्चिन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सरुन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित् सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजीनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रियः उपविश्यासने युज्यात् योगमात्मविशुद्धये समं काय शिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतिभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य
युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंज्ञितम् स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्प प्रभवान् कामांस्त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनस्कृत्वा न किंचिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतद् आत्मन्येव वशं नयेत् प्रशान्त मनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरीव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गुह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति
अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेत्तुर्मर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता नाह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत कश्चिद् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वतिः समाः शुचिनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्विदुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव हीयते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाध्यतमानस्तु योगी संश्रुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यानयोगो नाम षष्ठोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे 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 राम राम हरे हरे। हरे कृष्णा सुमंगला माता जी प्लीज अनम्यूट। हरे कृष्ण माताजी। हरे कृष्ण माता जी। हरे माताजी। अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्यासक्ता मनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यमशेषतः ज्ञानत्वेनेह भूयोनात् ज्ञानत्वमशिष्यते मनुष्याणां सहस्रेषु कच्चित् एतति सिद्धये यतमापि सिद्धानां कच्चिन्मां वेति तत्त्वतः भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहङ्कारम् इति यम्मे भिन्न प्रकृतिरष्टधा अपरेयमितस्वन्तानं प्रकृतिविद्ध मे परां जीवभूतां महाभावो येदं द्रार्थे जगत् एतदन्यनि भूतानि सर्वाणि उपराधया अहं कृष्णस्य जगतः प्रभवं प्रलयस्तथा मत्तं परतरं नान्येत कञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसो हंस अप्सु कौन्तेय प्रभास्मि शशिसूर्यो प्रणवं सर्ववेदेषु शब्दं हक्यपौरुषं ऋषु पुण्यगन्ध प्रतिवाच्च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां
विद्धि पार्थ सनातनं बुद्धिर्बुद्धि मम तास्मि तेजस्ते तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्मविरुद्धो भूतेषु कामेऽस्मि भरतहर्षभ ये चैव सात्विका भावा राजस्तापमनश्चायये मत्त एव तान् विद्धि न त्वहं तेषु ते मयि तिभिर्गुणमयि भार्वै येभिं सर्वमिदं जगत् मोहितं नाभिजानाति माभेयं परमोऽयं देवी हस्य गुणमयि मम माया दुरत्याय मामवेव ये प्रपद्यन्ते मायामेतां तरन्तते. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ, ಆಡಿಯೋ ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಬರ್ಲಿ, ಕೇಳಿಸ್ತಾ ಇಲ್ಲ. ವಾಲ್ಯೂಮ್ ಇಸ್ ವೆರಿ ಲೋ. ಸ್ವಲ್ಪ ಓಕೆ ಮಾತಾಜಿ. ಎಸ್, ಈಗ ಹೇಳಿ. ನಮಮಾಂ ದುಷ್ಟಕೃತಿನೋ ಮೂಢಃ ಪ್ರಪದ್ಯಂತೆ ನಾರಧಾಮ ಮಯಾಮಪಹರ್ತ ಜ್ಞಾನ ಆಸುರಂ ಭಾವಮಾಶ್ರಿತಃ ಚತುರ್ವಿದ್ಯಾ ಭಜಂತೆ ಮಾಂ ಜಾನಂ ಸುಕೃತನೋ ಅರ್ಜುನ ಆರ್ತೋ ಜಿಜ್ಞಾಸುರಾರ್ಥಿ ಜ್ಞಾನಿ ಚ ಭರತಹರ್ಷಭ ತೇಷಾಂ ಜ್ಞಾನಿ ನಿತ್ಯಯುಕ್ತಃ ಏಕಭಕ್ತಿ ವಿಶಿಷ್ಯತೆ ಪ್ರಿಯೋ ಹಿ ಜ್ಞಾನಿತೋ ನರ್ಥಂ अहं स च मम प्रियः उदारहं सर्व एवैते ज्ञानित्वात्तय्य मे त्वात्मतमतमतम् आत्ता आस्तितं सहि युक्ता मामेवानुत्तं गतिं बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यन्ते वासुदेवः सर्वमिति सममात्मा सुदुर्लभः कामस्त्रैत्रज्ञान प्रपद्यन्ते अन्य देवताः तं तं नियमास्ताय प्रकृत्या निरतः स्वाय यो यो याम्यां तनुभक्तः श्रद्धयार्चितमिच्छति तस्याचलां श्राद्धा तामेव विददाम्यहम् स्वताय श्रद्धयुक्ताय तस्य राधनमीहते लभते च ततं कामन् मय्य वै विहितान् हितान् अंतवत्तु फलं तेषां तद्भवत्यल्मेधाशां देवान् देवजो यान्ति मद्भक्त यान्ति मापपि अव्यक्तं व्यक्तिमापन्यं मन्यते मम बुद्धयः परं भावमनजन्तो मामवयं मनुत्तमं नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढो नाभिजानन्ति लोकमामयजमयम् वेदाहं समितिनातानि वर्तमानि चार्जुन भविष्याणि च भूतानि मां तु वेद कंचन इच्छादेश सम्मुतेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे याति परन्तप शेषं त्वत्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहिनी भुक्तां भञ्जते मां दृढव्रतः जरामरणमोक्षाय मामश्रितयन्तति ये ते ब्रह्म तद्विद्धुं कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैव मां साधियज्ञं चे विदु प्राणकालेयं यपि च मां ये विद्धु चेतसः ओम तत्सत् श्री भगवद्गीता उपनिषत्तु ब्रह्म विद्याय योग शास्त्रे श्री कृष्णार्जुन संवादे ज्ञान विज्ञान योगे नाम सप्तमोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे राम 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 हरे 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 राम हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण प्रत्युषा प्लीज हरे कृष्ण माताजी। अथ अष्टमोऽध्यायः अर्जुन उवाच
किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिको दिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरम् तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना पुरुषं परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयान् समनुस्मरेद्य सर्वस्य धातारमिचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्रणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्यन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च मूर्धन्यायात्मनः प्राणं नास्तितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्यवहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं न हर्याद् ब्राह्मणो विदुः रात्रिं युगसहस्राणां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तस्य सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्य हरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यत् सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोऽक्षरयुक्तः
अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिं नावृतिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः क्षणमासावुत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णश्क्षणमासा दक्षिणायनं तत्र चन्द्रमसञ्ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Krishna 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 Hare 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 Krishna, Hare Hare Rama Krishna, Rama Rama Hare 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 Rama, Hare Rama, Rama Rama, Hare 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 Hare. Rama Hare Rama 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 Hare Hare Krishna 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 Hare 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 Rama Hare Rama Hare Rama. yes, HV Bhagyalakshmi. Hare Krishna. Please raise your hand, HV Bhagyalakshmi. Mataji, Hare Krishna. Hare Krishna, Bhagyalakshmi. Is this HV Bhagyalakshmi? Yes. Hare Krishna Mataji. Hare Krishna. Hare Krishna. Start, madam. Om Shri Krishna Parabrahmane Namaha. Is it audible, Mataji? No, actually I have asked to do HV Bhagyalakshmi. You're not HV Bhagyalakshmi, right? ಹಿಂದೆ ಹೋಗ್ಲಾ ಸರಿಯಾಗಿದ್ಯಾ ಕೇಳಿಸ್ತಾ ಇದೆಯಾ ಓಕೆ ಮತ್ತೆ ನಾನು ಆಗಿಂದ ಕೇಳ್ತಾ ಇದ್ದೀನಿ ನೀವು ಅನ್ಮ್ಯೂಟ್ ಓಂ ಮಾಡಿ ಶ್ರೀ ಕೃಷ್ಣ ಹರೇ ಕೃಷ್ಣ ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ ಅಥ ನವಮೋಧ್ಯಾಯಃ ರಾಜವಿದ್ಯಾ ರಾಜಗುಹ್ಯಯೋಗಃ ಶ್ರೀ ಭಗವಾನುವಾಚ ಇದಂ ತು ತೇ ಗುಹ್ಯತಮಂ ಪ್ರವಕ್ಷ್ಯಾಮನಸೂಯವೆ ಜ್ಞಾನಂ ವಿಜ್ಞಾನಸಹಿತಂ ಯಜ್ಞಾತ್ವಾ ಮೋಕ್ಷ್ಯಸೇ ಶುಭಾತ್ ರಾಜವಿದ್ಯಾ ರಾಜಗುಹ್ಯಂ ಪವಿತ್ರಮಿದಮುತ್ತಮಂ ಪ್ರತ್ಯಕ್ಷಾವಗಮಂ ಧರ್ಮ್ಯಂ ಸುಸುಖಂ ಕರ್ತುಮವ್ಯಯಂ ಅಶ್ರದ್ಧಾನಾಃ ಪುರುಷಾಃ ಧರ್ಮಸ್ಯಾಸ್ಯ ಪರಂತಪ ಅಪ್ರಾಪ್ಯ ಮಾಂ ನಿವರ್ತಂತೆ ಮೃತ್ಯು ಸಂಸಾರವರ್ತ್ಮನಿ ಮಯಾ ತತಮಿದಂ ಸರ್ವಂ ಜಗದವ್ಯಕ್ತಮೂರ್ತಿನಾ ಮತ್ಸ್ಥಾನಿ ಸರ್ವಭೂತಾನಿ ನ ಚಾಹಂ ತೇಷ್ವವಸ್ಥಿತಃ ನ ಚ ಮತ್ಸ್ಥಾನಿ ಭೂತಾನಿ
पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाच्यम् अहमग्निरहं हुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णाम् उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यां दिवि देव भोगान् एतं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्म मनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः
तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते यान्ति देवव्रता देवां पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्य यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे ये मां भक्त्या तेषु च Hare Krishna Mataji. You are not audible, Mataji. Hare Krishna. Connection problem. अपि चेत् सुदुराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वच्चान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य एपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणः पुण्या भक्त्या राजश्रयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवाम् आत्मानां मत्परायणः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजगुह्य योगो नाम नवमोऽध्यायः। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा हरे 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 राम राम हरे हरे कृष्णा हरे कृष्णा हरे मल्लिका जी हरे कृष्णा मल्लिका प्लीज अनम्यूट। मल्लिका जी प्लीज अनम्यूट। हरे कृष्ण माता जी। हरे कृष्णा माता जी प्लीज स्टार्ट। हरे कृष्णा प्लीज स्टार्ट माताजी। ओके माता जी। अदा दशमोऽध्यायः विभूतियोगः श्री भगवानुवाच भूय एव महाबाहो वृष्णु मे परमं वसः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां स सर्वशः
ये यो माम् अजम् अनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमत्येषु सर्वभावैः प्रमुच्यते। उत्तिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं सा भयम् एव च अहिंसा समता दुष्टिस्तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव प्रदत्विदः। महर्षय सप्त पूर्वे सत्वारो मन्वस्तदा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः येदां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मद्वा भजन्ते माम् उदाभावसमन्विताः मच्चित्ता मत्कदप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं दुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मां उपयान्ति ते तेषां येवानुकम्पार्थम् अहम् अज्ञानं जन्तः नाशाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। परम् अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यासः स्वयं सैव प्रविशि मे सर्वं एतत्कृतं मन्ये यन्मन्वदसि केशव न हि ते भगवन् व्यक्तिं विदुदेवा न दानवाः स्वयं एवात्मनात्मानं एतत्त्वं पुरुषोत्तम भूतभावन भूतेषु देवदेव जगत्पदे वक्तुम् अर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वं व्याप्यधिष्ठसि कथं विद्याम् अहं योऽहिंस्त्वां सदा परिचिन्तयन् केषु केषु स्वभावेषु चिन्तयोऽसि भगवन्मया विस्तरणात्मनो योऽहं विभूतिं च जनार्दन भूय कथय तृप्तिः शृण्वतो नास्ति मे मृदम्। श्री भगवान् वाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रधान्यदकृश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूतशस्यसिदः अहम् आदिश्च मध्यं स भूतानामन्त एव च आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरंशुष्मान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशिः वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनस्सास्मि भूतानामस्मि सेदना रुद्राणां शङ्करस्सास्मि विद्वेषो यक्षरक्षसां
वशूनां भावगस्सास्मि मे ऋषिकरिणाम् अहं प्रोदसां समुख्यं स्वां वित्ति पार्थ प्रगस्पतिं सेनानानि अहं स्तन्ता सरसामस्मि सागरः महर्षीणां बृहत् अहं ग्रामसंज्ञेहमक्षरं यज्ञानं जप यज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवशीनां स नारदः गन्धर्वाणां चित्राद सिद्धानां कपिलो मुनि उच्चैश्रवम् अश्वानां विद्धि माम् अमृतोपवम् ऐरावदं गजेन्द्राणां नराणां न सरादिबम् आयुधानाम् अहं वज्रं धेनूनामस्मि कामधुक् प्रजनस्सास्मि गन्धर्वः सर्वाणामस्मि वासुकिः आनन्दस्सस्मि नाहानां वृणो यादसामहं पितॄणामर्यमां सास्मि यमः संयतामहं प्रह्लादस्सास्मि दैत्यानां कालकलयदामहं मृगाणां समृहेन्द्रहं वैनदेयस्य भक्षिणां पवनपादः पवदामस्मि रामशस्त्रपुरदामहं दशानां मकरस्सास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्धश्च मत्यं सैवाहम् अर्जुन अध्यात्मविद्याविद्यानां प्रवदादामहम् अक्षराणामहरोऽस्मि त्वन्तस्य सामाहसिहस्य स अहम् एवाक्षयकालो दादाहं विश्वदोमुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यदां कीर्तिश्रीवाक्यः सनारीणां समृद्धिं मे श्रुति क्षमः बृहत्साम तदा साम्नां गायत्री सन्दसाम्यहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं सलयदामस्मि तेजस्विनामहं जयोऽस्मि व्यवसाभयोऽस्मि सत्त्वं सत्त्वतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अव्यहं व्यासः कवीनां क्षणाकविः दण्डोदमयदामस्मि नीतिरस्मि जिगीषदां मौनं सैवास्मि गुह्यानां ज्ञानं ज्ञानवदामहं यच्चापि सर्वभूतानां बीजं तत्तहं अर्जुन न तत् अस्ति विना यत्सान् मया भूतं सरासरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्दभ एष दूतेश प्राप्तो विभूतेर्विस्तरो मया यत् विभूतिमत्सत्त्वं श्रीमत्पूर्जितम् एव वा तत्तत्येव गच्छत्वं मम तेजो संभवम् अथवा बहुनैतेने किं ज्ञानेन दार्दवार्जुन विष्टव्याहमिदं कृष्णम् एकांशेन स्थितो जहत् ओम श्री तत्सदिति श्री कृष्णार्पणमस्तु संवादे योगशास्त्रे ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे हरे राम राम हरे हरे।
Hare Krishna. Pavani, Hare Krishna, please unmute. Yes. Can I start, ma'am? Yes. Om Shri Paramatmane Namaha. Ata Ekadashodhyayah Vishwarupadasana Yogaha. Arjuna Uvacha Madanugrahaya Paramam Guhyamadhyatma Sangnitam Yatvayoktam Vachastena Mohoyam Vigato Mama Bhavapyayau hi bhutanam Shrutau vistarasho maya Tvattah kamalapatraksha Mahatyamapi chavyayam Yevametajjata tattvam Atmanam parameshvara Drashtumichhami te rupam Aishwaram purushottama Manyase yadi yachakyam Maya drashtumiti प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्री भगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोज्जतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि बाह्सदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकदा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषिं च सर्वानुरगां च दिव्यान् अनेकबाहूधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिश्यश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यतितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति
केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साज्या विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगाः तदैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसेऽग्रसमानः समं तात लोकान् समग्रान् वदनैर्ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देव वरप्रसीद विज्ञातुमिच्छामि भवन्तमाज्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे व्यवस्थितः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तदान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यदिष्टा युध्यस्य जेतासि रणे सपत्नान् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्य जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्राह्मणोऽप्यादिकत्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणश्च शाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः
पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सकेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सकेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोतवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूजच्च गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीज्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्ह 1 minute प्रियार्ह प्रियाः प्रियार्हसि देव सोढुम् ओके तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीज्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाज्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाज्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यहं नु लोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढः भावो दृष्ट्वा रूपं घोरमिदृग्ममेदं व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शन काङ्क्षिणः नाहं वेदैर्न तपसा न दानेन चेज्जया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मत्कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शन योगो नाम एकादशोऽध्यायः।
Hare Hare Krishna, Krishna, Hare Krishna, Krishna Hare Krishna, Hare, Hare Hare Rama, Rama, Hare Rama, Rama Hare Rama, Rama, Hare Hare. Krishna Krishna, Krishna, Hare Rama, Rama Rama, Hare Hare. Rama Rama. Hare Rama, Hare Rama, Rama Rama. Hare Krishna, Chennappa Gaurasheti Prabhuji, please unmute. हरे कृष्ण माता जी। Hare Krishna. अध्याय द्वादशाध्याय भक्ति योगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चापाक्षरमव्यक्तं तेषां के योगवित्तमाम्। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्त उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये तक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम्। संनियमेन्द्रियम् अग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशो अधिकरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय। अथा चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासे समर्थोषि मत्कर्म परमो भव मदर्पमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यति। अथैतदप्यशक्तोषि कर्तुं मध्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितनमो नो बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मानोद्विज्यते लोको लोकान्नोद्विज्यते च यः हर्षामर्षभयोद्वेगै मुक्तो यः सच्च मे प्रियः। अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान यः स मे प्रियः। समः शत्रौ च मित्रौ च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समः संगः विवर्जितः। तुल्य निंदा स्तुतिर्मानी संतुष्टो येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान ये मे प्रियो नरः। ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत परमाः भक्तासेतीव मे प्रिया।
ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगाश्रये श्री कृष्णार्जुन संवादे भक्ति योगानां द्वादशोऽध्याय। हरे Hare Krishna, Hare Hare Krishna, Krishna, Hare Krishna, Krishna Hare Krishna, Hare, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Rama Hare Hare, Hare, Hare Krishna, Hare Hare Krishna, Hare, Hare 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 Hare, Rama, Hare Rama Rama, Rama, Hare Rama Rama, Rama, Rama Hare Hare. Chapter 13, Sarita. She is already there. I thought she didn't join. Hare Krishna, Sarita. Please unmute and start. हरे कृष्ण माताजी। Hare Krishna. ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ विभाग योगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्र क्षेत्रज्ञमेव च एतद् वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्र क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक्षा यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा द्वेषसुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारागृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चान्यन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जन संसदि अध्यात्मज्ञाननित्यत्वम् तत्यज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानमिदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मवत्वात्तदविज्ञेय दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश्च गुणैश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना
अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युसंश्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति ततात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण हरे राम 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 हरे हरे राम राम हरे हरे जय श्री कन्नन, प्लीज अनम्यूट। राधे कृष्ण माता जी। हरे कृष्ण। ओम श्री कृष्ण परमात्मने नमः। श्रीमद् भगवद्गीता अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्मा मुनयः सर्वे परां सेतुम् इदो गताः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः सर्गेऽभिनोपजायन्ते प्रलयेन व्यदन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय भूत्यः सम्भवन्ति याः तासां ब्रह्म महत् योनिरहं बीजप्रदः पिता सत्त्वं रजस्तमहिति गुणाः प्रकृतिसम्भवाः निमत्नन्ति महाभागो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन सानः रसो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निमग्नानि कौन्तेय कर्मसङ्गेन देहिनम् तमस्वज्ञानसंविद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्रादेस्तन्निमग्नानि भारत सत्त्वं सुखे संजयति रजो कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा विद्यात् विवृत्तं सत्त्वम् इत्युत लोपप्रवृत्तिरारम्भः कर्मणाम् असमस्पृहा रसस्येतानि जायन्ते प्रवृत्ते परदर्शभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृत्ते गुरुनन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत् ततोत्पतितां लोकान् अमलां प्रतिपद्यते
रजसी प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्यागुः सात्विकं निर्मलं बलम् रजसस्तु बलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोघो तमसो भवतो ज्ञानम् एव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसाः नान्यं गुणेभ्य कर्तारं यदा दृष्टानुपश्यति गुणेभ्य यच्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणान् एतान् अधीत्यत्रेन् देहे देहसमुद्भवान् जन्म मृत्यु जरा दुःखै विमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गे त्रीन् गुणान् एतान् अधीतो भवति प्रभो किमाचार कथं चैतां त्रीन् गुणान् अधिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव न त्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो गुणैर्यो न विशाल्यते गुणा वर्तन्त इत्येवं यो वदिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोः तुल्यो मित्रादिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठागम् अमृतस्याप्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा कृष्णा कृष्ण हरे राम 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 हरे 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 कृष्ण हरे कृष्ण राम राम हरे हरे। पूज्य वृंदा देवीदासी माता जी, प्लीज अनम्यूट। यस माता जी, हरे कृष्ण। अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रतस्तस्य शाखा गुणा प्रवृद्धा विषया प्रवाला अधश्च मूलानि अनुसन्ततानि कर्माणुबन्धीनि मनुष्यलोके न रूपम् अस्येह ततोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा अश्वत्थम् एनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गगित्वयम् यस्मिन् गता न निवर्तन्ति भूह्या तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ता प्रतिष्ठा पुराणे निर्माणमोहाजितसङ्गदोषा आध्यात्मा नित्या विनिवृत्तकामः द्वन्द्वे विमुक्ता सुखदुःखसमग्ने गच्छन्ति या मूढा पदम् अव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामा परमं मम ममैवंशो जीवलोके जीवभूतः सनातनः मनसा षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यत् अवाप्नोति यच्चापि उत्क्रमातीश्वरः गृहीत्वैत्वानि संयति वायुर्गन्धन् इवाशयात् उत्क्रमामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानुचक्षुषः यतन्तो योगिनश्चैनं पश्यन्ति आत्मनि अविस्थितं यतन्तो अपि अक्रमन्तो अकृतात्मानो
नैनं पश्यन्ति अचेतसः यत् आदित्य गतं तेजो जगद्भाषसे अखिलं यत् चन्द्रांसि यत् चौग्नु तत् तेजो विधिमामकम् गम अविश्य च भूतानि धारयामि ओजसा अहम् ओजसा पुष्णामि चौषधी सर्वसोमो भूत्वा रसात्मकः अहं वैश्वनरो भूत्वा प्राणिनं देहमाश्रितः प्राणापाना समायुक्ता पचामि अन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मथ स्मृतिर्ज्ञानम् अपोहनं च वेदैश्च सर्वै अहम् एव वेद्यो वेदान्तकृत् वेदविद् एव चाहम् द्वौ इमौ पुरुषौ लोके क्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमा पुरुषस्त्वम् अन्या परमेति उदाहृतः यो लोकात्रयम् अविश्य बिभर्ति अव्यया ईश्वरः यत्क्षरम् अतीतो अहम् अक्षरत् अपि चोत्तमः अतो अस्मि लोके वेद स प्रतीसा पुरुषोत्तमः यो माम् एवम् असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतामं शास्त्रम् इदम् उक्तं मया नघ एतद् भूत्वा बुद्धिमान् कृता कृत्यश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। श्रीकृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे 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 राम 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 हरे हरे। Chapter 16, Sri Devi, please raise your hand. There are 4 Sri Devis. I am not able to find out who. Chapter 16, Sri Devi, please raise your hand. Srinivas KSMS. Hare Krishna. Yes, Srinivas KSNS. Can you recite chapter 16? Because Sridevi, I am not able to find. One Sridevi is there, she is not unmuting. Hare Krishna, madam. So I asked you to, so you are the one who I have allotted the chapter 16? No, madam. Okay, no problem. Yes. Yes, Srinivas KSNS. Can you please recite chapter 16? Hare Krishna. Hare Krishna, Mataji. Can you recite? Yes, sure. Yes, you can start. Shodasodhyayah Daivasura Sampat Vibhagayogaha Shri Bhagavan Uvacha Abhayam Sattva Samsuddhir Jnana Yoga Vyavastitihi Danam Damascha Yajnascha Swadhyaya Tapa Arjavam Ahimsa Satyamakrothastyagaha Santirapaishunam Daya Bhuteshva Loluptvam Madhavam Hrirachapalam Tejakshama Dhruti Saucham Droho Natimanita Bhavanti Sampadam Daivi Abhijatasya Bharata Dambho Darphobhimanascha Krodhah Parushyameva Ajnanam Chabhijatasya Partha Sampadamasurim
दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आशुर एव च दैवो विस्तरशः प्रोक्त आशुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुराशुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परं सम्भूतं किमन्य कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः Hare Krishna, you're not audible, Prabhuji. Please check your connection. Hare Krishna. Yes, anyone would like to continue? He is not audible. Yes, Shri Satya. प्रलयान्तमुपाश्रिताः कामोपभोगमपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थ अन्यायेनार्थसञ्चयान् इदमध्य मया लब्धम् इमं प्राप्ये मनोरथम् इदमस्तीदमपि ये भविष्यति पुनर्धनम् अशौ मया हतः शत्रुर्ह निश्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान्मुखी अढ्योऽभिजन वानस्मि कोऽन्योऽस्तिसदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचिन्तविभ्रान्त मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च न संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्य जस्रमशुभान् असुरीष्वेव योनिषु आशुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्तैव कौन्तेय तथो यान्त्यदमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामं क्रोधस्तथा लोभस्तदास्म्यादेतत्त्वं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः अचरत्यात्मनः श्रेयस्मतो याति परां गतिं यः शास्त्रविधिमुत्सृज्ञ वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहर्हसि इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां
योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसमृद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा हरे हरे कृष्ण कृष्णा हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 राम हरे राम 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 हरे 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 कृष्ण। पद्मा कामत, chapter 17. Yes, Mataji, please unmute. हरे कृष्ण माताजी। हरे कृष्ण। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयो अयं पुरुषो यो श्रद्धा स एव स। हरे कृष्ण Mataji. Background noise ತುಂಬಾ ಇದೆ. Please take care of your background noise and paper sound ಎಲ್ಲ ತುಂಬಾ ಬರ್ತಾ ಇದೆ. Please take care. यजन्ते सात्विका देवान् यक्ष रक्षांसि राजसाः प्रेतान् भूतगणाश्चैने यजन्ते तामसा जनाः। अशास्त्रवीतं घोरं तप्यन्ते ये तपो जनाः रम्भा अहंकार संयुक्ताः कामराग बलान्विताः कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां चैवान्तः शरीरस्थं तान् विद्या असुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयु सत्व बलारोग्य सुख प्रीति विवर्धनाः रस्याः स्निग्धाः स्थिरा वृद्ध्या आहाराः सात्विक प्रियाः। कट्वं लवणा अति उष्णा तीक्ष्ण रूक्ष विदाहिनः आहारा राजसस्ये इष्टा दुःख शोकामय प्रदाः। यातयामं गतरसं पूति पर्युषितं च यत् उच्छिष्टम् अपि चामेद्यं भोजनं तामसप्रियम्। अफलाकांक्षिभिर्युक्तो विधिदिष्टो य युज्यते यष्टम् अवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनम् असृष्टा अन्नं मंत्रहीनम् अदक्षिणम् श्रद्धाविहीरितं यज्ञं तामसं परिचक्षते। देवद्विज गुरु प्राज्ञं पूजनं शौचम् आर्चवम् ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्वं प्रियहितं च यत् स्वाध्यायम् अभ्यसनं चैव वाग्मयं तप उच्यते। मनः प्रसाद सौम्यत्वं मानं मौनम् आत्मविनग्रहः भावसंशुद्धि एतत् तपो मानसम् उच्यते। श्रद्धया परया तप्तं तपत् त्रिविधं नरैः अफलाकांक्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानस पूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसम् अचलम् अध्रुवम्। आत्मनो यत् पीडया क्रियते तपः परस्यो उत्साधना अर्थं वा तत्त्वाम समुदाहृतं। दातव्यम् इति यत् दानं दीयते अनुपकारिणे
देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत् उत्तुपकारार्थं फलम् उद्दिश्य वा पुनः धीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् आदेशकाले यत् दानम् अपात्रेभ्यश्च धीयते असत्कृतम् अवज्ञातं तत्तामसम उदाहृतम् ओम तत्सदिति निर्देशो ब्राह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मात् ओम इत्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम् तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च तदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्द पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया उतं दत्तं तपस्तत्त्वं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 कृष्ण हरे कृष्ण राम राम हरे हरे कृष्ण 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 Yes. Yes, Rajamma, please unmute and start till Shloka 37. Okay. ओके माताजी अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिसूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म नात्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदान तपः कर्म नात्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः न द्वेष्ट्या कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृतो शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्म फलत्यागी सा त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं
भवत्यत्यागीनां प्रेत्या न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे। सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम्। शरीरवाग्मनोभिर्यत् कर्म प्रारभते नरः। न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु या पश्यत्या कृतबुद्धित्वात् नासा पश्यति दुर्मतिः। यस्य नाहङ्कृतो बाहो बुद्धिर्यस्य न लिप्यते अत्वापि सा इमान् लोकान् नाहन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिदैवा गुणभेदतः। प्रोच्यते गुणसंख्याने यथा वच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृष्णावदेकस्मिन् कार्ये सक्तमैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। नियतं संगरहितं अरागद्वेषतः कृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषम् मोहदाराभ्यते कर्म यत्तत्तामसमुच्यते। मुक्तसंगो न हंहादि धृत्युत्साहसमन्वितः। सिद्ध्य सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्म फलप्रेप्सुः लुब्धो हिंसात्मको शुचिः। हर्षकोन्वितः कर्ता हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतः स्तब्धः कटो नैकृतिकोलसः। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानामशेषेण पृथक्त्वेन धनुञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये। बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्म अधर्मं च कार्यं चाकार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसावृता सार्वर्थान् विपरीतांश बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रिया क्रियाः योगेन अविचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयाशोकं विषादं मदमेव च नाविमुञ्चन्ति दुर्मेधाः धृतिः सा पार्थ तामसी। सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ।
अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम्। हरे कृष्ण माता जी। Yes, Vandana, please unmute. हरे कृष्ण। Hare Krishna. विषयेन्द्रिय संयोगात् यदग्रे अमृतोपमं परिणामे विस्मयेव तत्सुखं राजसं स्मृतं यद्गिरे चानुबन्धे च सुखं मोहनमात्मनः इन्द्रालस्य प्रमादोतं तथामस्मुदहर्तं न तदस्ति पृथिव्यां देवी देवेषु वा पुनः सत्तं प्रकृतिजैर्मुक्तं यदेभिः स्याति त्रिगुणे ब्रह्म क्षत्रिय विषयं शूद्राणां च परं तप कर्माणि प्रविभक्तानि स्वभावप्रभवे गुणे शमोदमस्तप शौचं शान्तिराजमरेव च ज्ञानं विज्ञानं सत्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजोदीप्तिदाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च शात्रं कर्म स्वभावजं कृषिगोरक्षवाक्षय्यं वैश्वकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मणि निरतः संसिद्धिं लभते नरः स्वकर्म निरतसिद्धिं यथा विद्यन्तं तत्क्षणं तथा प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्माणि तम् अव्याहं सिद्धिं विन्दन्ति मानव श्रेयान् स्वधर्मणो विगुणः परधर्मात्मसनुष्ठितां तत् स्वभाव नित्यं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वं वाहि दोषेण धूमेनाग्निवावृतात् असक्त बुद्धि सर्वत्र चितात्मा विगतसप्रः नैष्कर्म्य सिद्धिं परमां शून्यसेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे सनासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धिया विशुद्ध्या युक्तो नित्यात्मानं नित्यमय च शब्दादीन विषयं सात्वक्मं रागद्वेषो व्यदस्य च विविक्तसेवी लक्वाशी यत्वा कायमानस ध्यानयोग परो नित्यं वैराग्यं समुपाश्रित अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मम शांतो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोषति न कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मां विजानाति यावान् यस्मिन् तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदन्तरं सर्वकर्मण्यपि सदा कुर्वाणो मदव्यमुपाश्रय मत्प्रसादाद् वाप्नोति शाश्वतं मदव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यास्य मत्पर बुद्धियोगमुपाश्रित विच्युत सततं भव मच्युत सर्वगुणानि मत्प्रसादान्तरिष्यसि अथ चेत्तं अहंकारं न शोष्यसि विनङ्क्षति यदहंकारमाश्रित्य न यो तस्य इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृतिस्तां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यमोषोऽपि तत् ईश्वर सर्वभूतानां हृदयेऽर्जुन तिष्ठति ब्राह्मण सर्वभूतानि यन्त्रारूढानि मायया
तवेम शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्ति स्थानं प्राप्स्य शाश्वतम् इति ज्ञानमव्याख्यातं गुह्यतं मया विमर्शेत शेषेण ततिशासि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वच इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मनाभमत्तो मत्याजी मां नमस्कुरु मामे वेश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्याज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयासिं मा शुचि इदं ते न तपस्काय न भक्ताय कदाचन न चाक्षुषुषवे सवाक्यं न च मांसु योभसूयति य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तं वै परं कृत्वा मामे वेश्यस्य संशय न च तस्मात् मनुष्येषु कस्मिन् मे प्रियकृतम भविता न चेत् तस्माद् अन्य प्रियतरो भुवि अध्येष्यते च इमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मति श्रद्धावान् सूयश्च शृणुयादपि यो नर सोऽपि मुक्त स्वभालोकान् प्राप्नुयात् पुण्यकर्मणाम् कश्चिदेत श्रुतं पार्थ तत्त्वेकाग्रे चेतसा कचित् ज्ञानसम्मोहं प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहसमृद्धिलब्धा त्वत्प्रसादं मया च स्थितोऽस्मि तत्सन्देहः करिष्यते वचनं तव संजय उवाच इत्थं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं श्रोत्रशम् अद्भुतं रोमहर्षणं व्यासप्रसादः श्रुतवान् एतद् गुह्यतमं परं योगं योगेश्वर कृष्णात् साक्षात् कथितः स्वयं राजन् समृतं संवादमिमं दत्तं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तत्र संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूतिर्गुर्वाणीतिर्मतिर्मम ॐ तत्सदि इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे कृष्णा हरे राम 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 हरे हरे कृष्णा हरे कृष्णा हरे राम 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 हरे हरे कृष्णा हरे कृष्णा हरे हरे राम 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 हरे हरे श्रीमद् भगवद गीता ग्रंथराज की जय, श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय, अनंत कोटि वैष्णव वृंद की जय, निताय गौर प्रेमानंदे हरे हरे Hare Krishna. Thank you so much, all the dear devotees. On behalf of ISKCON Mangalore, I would like to sincerely thank all the reciters for their time and effort, and also all the devotees for joining us to make this program a great success. We are grateful for the continued support each of you have displayed and appreciate your generous contribution for our noble cause. You may contribute through the link shared in the chat box now. Also, for next Ekadashi, those who wants to recite shlokas, please mention your name, chapter number, and the phone number. We will confirm you. After confirmation only, you will get the message of confirmation for reciting the shlokas. Hare Krishna. Yes, this is the
donation link I am sharing here. Hare Krishna.